दशकं 68 गोपिकानां परम आह्लादः। तव विलोकनात् गोपिकाजनाः प्रमदसङ्कुलाः पङ्कजे क्षण अमृतधारया सम्प्लुता इव स्तिमिततां ददुः त्वत्पुरोगताः। तदनु काचन त्वत्कराम्बुजं सपदि गृह्णति निर्विशङ्कितं गणपयोधरे सन्निधाय सा पुलकसंवृता तस्तुषीचिरं तव विभोपरा कोमलम्बुजं निजगलान्तरे पर्यवेष्टयत् गलसमुद्गतं प्राणमारुतं प्रतिनिरुन्धति इवातिवर्षुला अपगतत्रपा कापि कामिनी तव मुकाम्बुजात् पूगचर्वितं प्रतिगृह्यतत् वक्त्रपङ्कजे निदधति गताः पूर्णकामतां विकरुणो वने संविहाय माम् अपगतोऽसि काः त्वामिह स्पृशेत् इति सरोषया तावदेकया सजललोचनं वीक्षितो भवान् इति मुदाकुलैः वल्लवीजनैः सममुपागतोः यामुने तटे मृदुकुचाम्बरैः कल्पितासने गुसृणबासुरेः पर्यशोभताः कतिविधा कृपा केऽपि सर्वतो धृतदयोदयाः केचिदाश्रिते कतिचिदीदृशा मादशेष्वपि इत्याभिहितो भवान् वल्लवीजनैः अयि कुमारिका नैव शङ्क्यतां कठिनता मयि प्रेमकातरे मयि तु चेतसो वोऽनुवृत्तये कृतमिदं मया इत्यूचिवान् भवान् अयि निशम्यतां जीववल्लभाः प्रियतमो जनो न ईदृशो मम तदिह रम्यतां रम्ययामिनीषु अनुपरोदमित्यालपो विभो इति गिराधिकं मोदमेधुरैः व्रजवधूजनैः साकमारमन् कलितकौतुको रासखेलने गुरुपुरीपतेः पाहि मां गदात्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।